ॐ श्रीगकारगणेश अष्टोत्तरशतनामावली ॐ रूपाय नमः ॐ गणेशाय नमः ॐ गणपण्डिताय नमः ॐ गणनीयाय नमः ॐ गणाय नमः ॐ गण्याय नमः वों गणनातीतसद्गुणाय नमः वों गगनादिकसृजे नमः वों गङ्गासुताय नमः ओं गङ्गासुतार्चिताय नमः वों गङ्गाधरप्रीतिकराय नमः वों गवीसेड्याय नमः वों गदावहाय नमः वों गदाधरसुताय नमः वों गजपज्यात्मककवित्वादाय नमः ॐ गजास्याय नमः वों गजलक्ष्मीपतये नमः ॐ गजवाजिरथप्रभाय नमः वों गङ्गानिरतशिक्षाकृते नमः ॐ गणितज्ञाय नमः ॐ गणोत्तमाय नमः ॐ गण्डदानाञ्चिताय नमः वों गन्त्रे नमः वों गण्डोपलसमाकृतये नमः वों गगनव्यापकाय नमः वुं गम्याय नमः वों गमनादिविवर्जिताय नमः वों गण्डदोषहराय नमः वों गण्डभ्रमद्भ्रमरकुण्डलाय नमः वों गतिदाय नमः वों गतागताग्नाय नमः ॐ गतमृत्यवे नमः वों गतोद्भवाय नमः ओं गन्धप्रियाय नमः ओं गन्धवहाय नमः ओं गन्धसिन्दूरभृङ्गाय नमः ओं गन्धादिपूजिताय नमः वों गव्यभोक्त्रे नमः ओं गद्दादिसन्नुताय नमः वों गरिष्ठाय नमः वों गर्भिदे नमः ॐ गर्भहराय नमः वों गरलभूषणाय नमः वों गविष्टाय नमः ओं गज्जितरवाय नमः ओं गम्भीरहृदयाय नमः वों गदिने नमः वों गलत्कुष्ठुहराय नमः वों गर्भप्रदाय नमः वों गर्भरक्षकाय नमः वों गर्भधाराय नमः वों गर्भवासिज्ञानप्रदाय नमः वं गरुत्मत्तुल्यजवनाय नमः वं गरुडध्वजवन्दिताय नमः वों गयेडिताय नमः वों गया श्राद्धफलदाय नमः वों गयाकृतये नमः वों गदाधरावतारिणे नमः वों गन्धर्वनगरार्चिताय नमः वों गन्धर्वगानसन्तुष्टाय नमं वों गरुडाग्रजवन्दिताय नमः वों गनरात्रसमाराज्याय नमः वों गर्हनस्तुतिसाम्यधिये नमः वों गर्तावनाभये नमः वों गव्यूतिदीर्घतुण्डाय नमः वोङ्गवस्तिमते नमः वों गर्हिताचारदूराय नमः गरुडो फलभूषिताय नमः वों विक्रमाय नमः वों गन्धमोषकवाजिने नमः वों गताश्रेयाय नमं गवेशनीयाय नमः वों गहनाय नमः वों गहनस्तमुनिस्तुताय नमः वों गवयच्छिदे नमः वों गण्डकभिदे नमः वों गह्वारापदवारणाय नमः वों गजदन्तायुधाय नमः वों गजद्रिपुघ्नाय नमः वों गजकन्निकाय नमः वों गज नमः नमं वों गणाध्यक्षाय नमहं वों गणाचिताय नमं वों गनिकावर्तनप्रीताय नमं वों गच्छते नमः वं गन्धफलिप्रियाय नमः वों गन्धकादिरसाधीशाय नमः वं गणकानन्ददायकाय नमः वों गर्ह्यतुच्छनुर्पत्रे नमः वों गण्डकी गाहनोत्सुकाय नमः वं गण्डूशीकृतवाराशये नमः वों गरिमालगिमादिदाय नमं वों गवाक्षवस्सौदवासिने नमः वों गर्भिताय नमं वों गर्भिणीसुताय नमः वों गण्डमादनशैलाभाय नमः वों गण्डभेरुण्डविक्रमाय नमः ॐ गदिताय नमः ॐ गद्गदारावसंस्तुताय नमः वों गह्वरीपतमे नमः ॐ गजेले नमः ॐ गरीयसे नमः ॐ गज्येय नमः वों गतबिदे नमः वों गदितागमाय नमः वों गर्हणीयगुणाभावाय नमः वों गङ्गादिकशुचिपदाय नमः वों गणनातीतविद्याश्रियाय नमः वों बलायुष्यादिद्रायकाय नमः नारद उवाच प्रणम्य शिरसा देवम् गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्यमायुष्कामादसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्दकं लम्बोदरं पञ्चमञ्च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तदाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसंयं यः पठेन्नर न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यादिलभते विद्यां धनादिलभते धनं पुत्रादि लभते पुत्रान् मोक्षादि लभते गतिं जपेद्गणपतिस्तोत्रम् षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशय अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत्सर्वा गणेशस्य प्रसदत इति श्रीनारदपुराणे सङ्कष्टनाशनं नाम गणेशस्तोत्रम्